আজকে আমাদের শেষ উপস্থাপন। গতকাল আমরা দেখেছি যম এবং নচিকেতার সংবাদ কঠোপনিষদ থেকে। এমনই আরেকটি বিখ্যাত উপনিষদ সামবেদীয় ছান্দোগ্য উপনিষদ। সামবেদীয় ছান্দোগ্য উপনিষদের ষষ্ঠাধ্যায়ে সদ্বিদ্যা প্রকরণ নামে একটি প্রকরণ আছে। সেখানে শ্বেতকেতু বলে এক বটুক বা ব্রহ্মচারী, সে গুরুকুল থেকে নিজের বিদ্যাধ্যয়ন সম্পন্ন করে যখন ফিরছে, তখন পিতা তাকে বলছেন, তুমি কি ব্রহ্মবিদ্যা শিখেছ? তখন শ্বেতকেতু বলছে যে না, এটা আমার জানা নেই। এবং সেই সময় আরুণী পিতা শ্বেতকেতুকে ব্রহ্মবিদ্যার উপদেশ করছেন। এবং এই উপদেশ অত্যন্ত গুরুত্বপূর্ণ এই কারণে বলা হয়, অদ্বৈত বেদান্তে 4টি মহাবাক্য রয়েছে 4টি উপনিষদে। প্রজ্ঞানম ব্রহ্ম, অয়মাত্মা ব্রহ্ম, তত্ত্বমসি, অহম ব্রহ্মাস্মি। এর মধ্যে তত্ত্বমসি এই বাক্যটিকে বলা হয় উপদেশ বাক্য। এবং অদ্বৈত বেদান্তের ব্যাখ্যাকাররা বলেছেন, শ্রীমদ্ভগবদ্ গীতা এই তত্ত্বমসি বাক্যেরই ব্যাখ্যাস্বরূপ। তার 6টি অধ্যায়ে তত্ত্বমসি 3টি পদ আছে। 6টি অধ্যায়ে একটি পদ, দ্বিতীয় ষটক মানে দ্বিতীয় 6টি অধ্যায়ে দ্বিতীয় ত্বম পদ, এবং শেষে অসি পদের ব্যাখ্যা করা আছে। এই অংশটিকে নাটকীয়ভাবে পরিবেশন করবে আমাদের বিভাগের MA প্রথম বর্ষের 2 জন ছাত্র, সৌরভ ঘোষ এবং বুদ্ধদেব মণ্ডল। अभिवादे भवन्तं मे पीतः। प्रत्यभिवादे हे सौम्य। अपि ते कुशलं? कथं गुरुभ्यः अधीतं? किं किं ज्ञातं? किं वा इतोपि ज्ञातव्यम् इति मन्यसे? 12 वर्षैः सर्वे वेदाः साङ्गाः मया अधीताः। यद् यद् ज्ञातव्यमस्ति तत्सर्वं मया ज्ञातम्। इतः परं मया किञ्चिदपि ज्ञातव्यं न अवशिष्यते। अरे, अयं मम पुत्रः अनुचानमानि स्तब्धैव दृश्यते। अयम् अहङ्कारस्य श्रेयसे न भवति। अस्मै सद्धर्मस्य उपदेशः कर्तव्यः। अस्तु। हे सौम्य, किं तमादेशं पृष्टवान् आचार्याय? येन आदेशेन श्रुतेन अश्रुतं श्रुतं भवति, अमतं मतं भवति, अविज्ञातं विज्ञातं भवति। वेदान् सर्वान् त्वम् अधीतवान्, किन्तु आत्मतत्त्वं जानासि किम्? आत्मतत्त्वम्? इदम् आत्मतत्त्वं किं? तद्विषये किञ्चित् विवृत्य वदतु कृपया। यथा सौम्य एकेन मृत्पिण्डेन सर्वं मृन्मयं विज्ञातं स्यात्, वाचारम्भनं विकारो नामधेयं मृत्तिकेत्येव सत्यम्। यथा सौम्य एकेन लोहमणिना सर्वं लोहमयं विज्ञातं स्यात्, वाचारम्भनं विकारो नामधेयं मृत्तिकेत्येव सत्यम्। पश्य, इमं मृदा निर्मितं घटम्, अस्य सत्त्वं मृत्तिका एव। अस्य मृत्तिकामयस्य घटस्य स्वरूपं भवता ज्ञातं चेत् अस्य मृत्तिकामयस्य विग्रहस्य स्वरूपमपि भवता ज्ञायते। एवम् अयं लोहमय पदार्थः, अस्य स्वरूपं भवता ज्ञातं चेत् सर्वविधस्य लौहमय पदार्थस्य ज्ञानं भवतः भवति। इदमेव एकविज्ञानेन सर्वविज्ञानम् इत्युच्यते। किन्तु तात, एकविज्ञानेन सर्वविज्ञानं कथं? गणितज्ञानेन इतिहासज्ञानं न भवति खलु? तर्हि कथम् एकविज्ञानेन सर्वविज्ञानं? हे प्रियदर्शन, नायं दोषः। पश्य, कार्यं कारणात् पृथक् न भवति। कारणं यदि भवता ज्ञातं चेत् तर्हि तस्मात् सर्वं कार्यं वस्तु भवता ज्ञायते। तात, कार्यकारणविभागः लोके कुतः वर्तते? पश्यन्तु, अयं घटः, अस्य कारणभूता मृत्तिका। यदि मृत्तिकाघटयोः पार्थक्यं नास्ति तर्हि मृत्तिका घटः इत्येवं पृथक् व्यवहारः नामभिः किमर्थम्? हे सौम्य, पश्य, अयं घटः, अयं विग्रहः, एते अनयोः यः भेदः स तु नाम्नः रूपस्य च भेदः। सत्त्वं तु उभयोः समानम्। अयं घटः, अयं विग्रहः, एते सर्वे विकाराः मृत्तिकायाः। परमार्थतः कारणभूत मृत्तिका एव सत्यम्, अन्यत् सर्वम् अनित्यम् इति विजानीहि। अरे, पिता तु किमपि आश्चर्यकरमेव ब्रवीति किल? ईदृश किञ्चन तत्त्वं गुरुभिः मह्यं तु न उपदिष्टम्।
किन्तु इदं तत्र न अधीतम् इति कथयामि चेत् पिता पुनः मां गुरुकुलं प्रेषयति। पुनः 12 वर्षाणि तत्र स्थित्वा प्रातः उत्थाय होमश्रद्धायादिकं कर्तव्यम्। आतपे वृष्टौ शैत्ये अरण्याद् अरण्यं भ्रमित्वा भ्रमित्वा समिदाहरणं कर्तव्यं। पुनः विरसम् आश्रमभोजनम् इङ्गुदिफलतैलेन जटाबन्धनं बल्कलवासः अहो चिन्तनेन एव भयमुद्गच्छति। न पुनः गुरुकुलवासमिच्छामि। एवं करोमि पितः किमपि विचित्रमेव भाषते भवान्। अद्भुतं किमपि तत्त्वं श्रोतुमिच्छति मत्तः, किन्तु ईदृशं तत्त्वम् अहं किं मम गुरवः अपि न जानन्ति। गुरुकुले एतावत्सु वर्षेषु मया कदापि ईदृशतत्त्वस्य आलापः नैव श्रुतः। अरे, अयं मे पुत्रः गुरुकुलवासात् भीतः पुनः गुरुकुलं गन्तुम् अनुत्सुकः, अतः गुरूणाम् उपरि स्वीयाम् अज्ञताम् आरोपयति। अस्तु, भवतु, एनं स्वयं बोधयामि। हे सौम्य, पश्य, इदं पुरतः दृश्यमानं जगत् उत्पत्तेः प्राक् सदेव आसीत्। केचन कथयन्ति इदम् असतः एव उत्पन्नं, किन्तु त्वं चिन्तय, कथम् अभावात् भावपदार्थस्य उत्पत्तिः भवेत्? तात अभावात् तु भावपदार्थस्य उत्पत्तिः न भवति इति सम्यगेव प्रोक्तं मन्ये। किन्तु पश्यन्तु भवान्, घटात् घटान्तरं किम् उत्पद्यते? तैः कथमिदं वक्तुं शक्यते भावात् भावान्तरस्य उत्पत्तिः जायते इति? हे वत्स, सतः सदन्तरं न जायते, किन्तु तत् सदैव संस्थानान्तरेण अवतिष्ठते इति विद्धि। यथा सर्प एव कुण्डली भवति, अस्तु तात, सदैव आसीत्, ततः किम्? ततः तत् सत् एकमेव आसीत्, किन्तु तेन सङ्कल्पितं यत् अहं बहु भविष्यामि। ततः तेजसः सृष्टिः अभवत्, तेजसः जलम् आविष्कृतं, ततः अन्नादीनाम् उत्पत्तिः अभवत्, ततश्च समग्रसृष्टिः समुत्पन्नाः। एवं त्रिविधकर्णद्वारेण पृथिवी, जलं, वायुः, अग्निः, आकाशम् इति महाभूतानि सृष्टानि। ततः ततः अन्नादेः त्रिविध परिणामः। तस्य सूक्ष्मभागः प्राणः, मनः, मनः अन्नमयं, तस्य स्थूलभागः प्राणः, प्राणः जलमयः, तस्य कारणभूता वाक् शब्दमयी, सा अग्नितत्त्वमयी भवति। एवं षोडशकलाविशिष्टः जीवः पुरुषः इति अत्रैव अवगन्तव्यः। तस्य जीवस्य सुषुप्तौ शुद्धसत्ता अनुभूयते, तदा तस्य शपिति इति नामान्तरं शास्त्रेषु कल्पितम्। एवं इत्थं क्रमेण इदं सर्वं जगत् तस्मात् एकस्मात् सतः उत्पन्नम् इति जानीहि। तदेव सत् आत्मतत्त्वं भवति। तेनैव आत्मना इदं सर्वं जगत् चेतनं भवति। अतः हे श्वेतकेतु, त्वम् इदं विकारो जातं यत् अनुभवसि तत् तव स्वरूपं नास्ति, तत्त्वमसि, तत् सदेव त्वं भवसि। तात, सुषुप्तौ जीवाः प्रतिदिनं सत्स्वरूपाः सम्पद्यन्ते इति प्रोक्तवान् भवान्, किन्तु भग्ननिद्रस्य तु तद्ज्ञानं नवशिष्यते। तदा तु सः आत्मानं शरीर मनो बुद्धि अहङ्कारादिभिः एकीभूतं मन्यते कथम्? हे सौम्य, पश्य, मधुमक्षिकाः नैकानां वृक्षाणां रसान् सङ्गृह्णन्ति, तदा सर्वे रसाः मधुपटले मधुत्वेन एकीभावं गच्छन्ति। तदा अयं कमलस्य रसः, अयं निम्बस्य रसः इति विवेकं कर्तुं न शक्नुमः। तद्वत् सर्वे जीवाः सुषुप्तौ स्वरूपं प्राप्ताः आत्मनः नामरूपजातं परिचयं विस्मरन्ति। यथा अहम् अयम् अहम् अमुकस्य पुत्रः, अमुकं कार्यं करोमि इत्यादि ज्ञानं न भवति। एकरूपत्व प्राप्ति कारणादेव ग्राह्य ग्राहक भेद रूपं विकल्पं जीवाः न लभन्ति, किन्तु एकरूपतां प्राप्ताः आत्मनः सद्रूपत्वम् अवगम्य एकरूपाः न जाताः इत्यतः पुनः उत्थानकाले अहम् अयम् अमुकस्य पुत्रः, सिंहः, मनुष्यः, व्याघ्रः इत्येवं बोधः उत्तिष्ठति। अतः हे श्वेतकेतु, त्वं नामरूपजातं जगत् आत्मत्वेन अज्ञात्वा तत् सदेव त्वमसि इति विजानीहि। तात, न अवगतं मया। पश्यन्तु, कश्चित् स्वकीयगेहे सुप्तः अस्ति, उत्थाय ग्रामान्तरं गतः, सः जानाति स्वगृहात् आगतः अहमिति, तथा सतः आगतोऽस्मि इति कुतः जन्तूनां ज्ञानं न भवति? हे पुत्र, पश्य, सर्वदिक्षु स्यन्दमानाः नद्यः समुद्रादेव समुत्पन्नाः।
सामुद्रिकं जलं वृष्ट्यात्मना पतितं गंगा यमुना रूपेण एकरूपतं प्राप्ताः। तदा ताः नद्यः एकरूपतं प्राप्ताः। अहं अहं गङ्गास्मि, अहं यमुनास्मि इत्येवं न विजानन्ति। आम्। तदा एकरूपतं प्राप्ताः गंगा अहमस्मि, यमुना अहमस्मि, जलात्मना समुद्र एव इति न अवगच्छन्ति। तद्वत् सर्वे जीवाः सतः आगम्यपि अहं सतः आगता इति न अवगच्छन्ति। तात तथापि नावगतम्। पश्यन्तु, जले तरङ्गफेन बुद्बुदादयः उत्थिताः पुनः जलमेव भवति, तदा ते नश्यन्ति इति व्यवहारः। किन्तु जीवः अविनश्वरः इति उच्यते कथमिदम्? हे सौम्य, पश्य, कस्यचित् क्षीणः वृक्षस्य मूले ताडयेत् ततः रसः स्रवति, तस्य अग्रभागे मध्यभागे वा ताडयेत् ततः अपि रसः स्रवति। रसः तु वृक्षस्य सर्वभागे समानतया विराजते। तस्य कारणेन स वृक्षः मृत्तिकायाः रसं पीत्वा जीवति। किन्तु यदा एका शाखा शुष्यति तदा तां शाखां स रसः जहाति, अन्यत्र तु सर्वत्र रसः भवति। एवं समग्र जगति जीवः विराजते। तस्य कर्मानुसारेण एकैकं शरीरं जहाति। यदा सर्वं कर्म समाप्यते तदा समग्रमेव शरीरं जहाति। एवं यथा वृक्षस्य यस्मिन् भागे रसः नास्ति, रसः अस्ति, स भागः जीवति, तद्वत् जीवः यत् शरीरम् आश्रयति तत् शरीरं जीवति। सचेतन जीवः एव त्वं, न तु शरीरादिकम् इति विजानीहि। हे तात, तथापि अस्ति विचिकित्सा। कथमिदं महज्जगत् अतीव सूक्ष्मात् सतः उत्पद्यते? हे पुत्र, पश्य, इदं फलं गृहाण, अस्य छेदनं कुरु। किमत्र पश्यसि? सूक्ष्मबीजानि सन्ति। एतेषु एकस्य बीजस्य भेदनं कुरु। किमत्र पश्यसि? न किञ्चन भगवन्। पश्य, भिन्ने बीजे वृक्षः नास्ति, किन्तु अस्मादेव बीजात् महावृक्षः उद्भवति किल। अतः अनोः अपि अनुतरात् सतः इदं नाम रूपजातं जगत् समुत्पन्नम्। अस्मिन् विषये श्रद्धा अपेक्षते। किन्तु तात, यदि सत् एव जगतः मूलं, तर्हि तत् कुतः न उपलभ्यते? हे सौम्य, इदं पिण्डरूपं लवणम् उदके स्थापय। जले क्षिप्तं लवणं जलात् पृथक् कुरु। तात, लवणखण्डः तु जलेन एकीभूतः अस्ति, कथं तस्य पृथक्करणम्? अस्तु, जलस्य अग्रभागात् मध्यभागात् अन्त्यभागात् च आचमनं कुरु। तात, सर्वत्र लवणमस्ति इति अनुभूयते। पश्य, निलीनं लवणं विद्यमानमपि भवता द्रष्टुं न पारयसि, किन्तु तत् अस्ति इति तस्य आचमनेन अवगन्तुं शक्ष्यसि। तद्वत् तत् एकं जगत् कारणीभूतं सत् अवश्यं, निश्चयेन अवश्यं सर्वत्र अस्ति। लवणमिव व्यक्तमस्ति, यस्मात् सर्वं सद्रूपेण प्रतीयते। तत्त्वमसि, तत् सदेव त्वं भवसि इति जानीहि। किन्तु तात, यद्यपि लवणं चक्षुषा द्रष्टुं न अप्रभं, किन्तु इन्द्रियैः तद् अवगन्तुम् उपलब्धुं शक्नुयामः। किन्तु इन्द्रियैः अवगन्तुम् अशक्यं सद्वस्तु केन उपयन्त्रेण शक्नुयामः? हे वत्स, गन्धारपुरुषदृष्टान्तं पश्य। कदाचित् गन्धारदेशात् चत्वारः तस्कराः एकं जनं हस्ते बद्धा तस्य नेत्रे पिधाय तम् अरण्यम् आनीय अरण्ये तम् अत्यजन्। ततः एकः सः पुरुषः भयेन उच्चैः आक्रोशति स्म। तदा कश्चन कारुणिकः यतिः तत्र समागम्य तं बन्धनात् विमोच्य अरण्यात् बहिः आनीय गन्धारदेशस्य मार्गम् उपदिष्टवान्। हे श्वेतकेतो, त्वमपि कामक्रोधादिभिः
तस्क्रैः विसृष्टः अस्ति अस्मिन् संसाररूपे अरण्ये। अतः कश्चन परमकारुणिकः आचार्यः तत्त्वमसि इत्यादिभिः उपदेशैः तव स्वरूप उपलब्धेः मार्गम् उपदिशति। तेन मार्गेण जीवः स्वस्वरूपं कण्ठे विद्यमानमपि विस्मृतं कनकम् इव अवभासते। अतः श्रुतिः वदति आचार्यवान् पुरुषो वेद। अतः त्वं त्वमपि योग्यं ब्रह्मविद् वरिष्ठं गुरुम् उपागच्छ। ॐ शान्ति शान्ति शान्तिः। हरिः ओं तत्सत्।